इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् स्कंदधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। स्कंदः स्कंदः इत्यस्य प्रसिद्धः अर्थः षण्मुखः। भगवान् षण्मुखः। सर्वाः देवताः एकस्यैव परमात्मनः रूपविशेषाः इत्यभिप्रायेण स्कन्दवाचकशब्देन अपि भगवान् नारायणः स्तोतुं शक्यते इति निरूपणं सम्भवति। शब्दस्य निष्पत्तिः कथम् इत्युक्ते स्कन्दधातुः वर्तते स्कन्दति गच्छति इति अस्ति। तर्हि स्कन्दति अमृतरूपेण गच्छति स्रवति इत्येवं स्कन्दः। गतिशोषणयोः स्कन्धि गतिशोषणयोः इति धातुः अच् प्रत्ययः स्कन्दः इति रूपं जायते। गीतायामपि सेनानीनाम् अहं स्कन्दः इति भगवता उक्तं। तद्वचनानुसारेण स्कन्दशब्दः भगवत्परतया अत्र स्वीक्रियते। स्कन्दधरः इति अनन्तरं नाम। पूर्वदेव स्कन्दधातोः अच् प्रत्यये स्कन्दः इति शब्दो जायते। धृधातोः धृञ् धातोः अच् प्रत्यये धरः इति शब्दो जायते। तर्हि स्कन्दं दधार, स्कन्दं धृतवान् यः भगवान् सः स्कन्दधरः। स्कन्दं दधार इति स्कन्दधरः इति व्युत्पत्तिर्वक्तव्या। पुराणकथानुसारं सुरासुराणां युद्धे कदाचित् स्वशक्त्या भगवान् स्कन्दमपि दधार इति वर्तते। तस्य धारणं कृतवान्, रक्षणं कृतवान् इत्यस्ति। अतः स्कन्दधरः इति नाम आगतं। स्कन्दधराय नमः, स्कन्दाय नमः इति पूर्वं द्वितीयस्य नाम्नः स्कन्दधराय नमः। अनन्तरं धुर्यः इति तृतीयं नाम। धुर्विहिंसायाम् इति हिंसार्थकः कश्चन धातुः, तस्य क्विबन्तरूपं धुर्यः इति। धुर्वति हिनस्ति इति प्रथमं धूशब्दः निष्पादनीयः। तथा च क्विप्रत्ययं कृत्वा धुर्वधातोः क्विप्रत्ययं कृत्वा धुर्यशब्दो न भवति, धूः इति शब्दो जायते। धूः नाम कोऽर्थः? धूः नाम भारः इत्यर्थः। सः अर्थः कथम् आगतः इत्युक्ते वोढारं हिनस्ति इति। धुर्वति इत्युक्ते हिनस्ति। कं हिनस्ति? वोढारं, यः भारं वहति तं हिनस्ति, तं पीडयति इति कृत्वा भारः धूशब्देन उच्यते, धूशब्देन उच्यते। धूः धुरं वहति इति धुर्यः। धूः धुरौ धुरः धुरम् इति द्वितीया एकवचनं। धुरं वहति इति धुर्यः इति यत्प्रत्ययः। यत्प्रत्यये कृते धुर्यः इति रूपं भवति। समस्तं धुरं भारं वहति भगवान् इति कृत्वा धुर्यः इति शब्देन भगवान् स्तूयते। धुर्याय नमः इति चतुर्थ्यां वक्तव्यम्। अनन्तरं वरदः, वरं ददाति इति वरदः। वरान् ददाति, वरं ददाति किमपि वक्तुं शक्यते। वरान् ददाति इति वरदः। दान्यधातोः कप्रत्ययः। वृञ्धातोः कर्मणि अप्रत्यये वरः इति शब्दः। अभिमतः, अस्माकं यद् अनुकूलत्वेन प्रतीयते सः वरः इति। अभिमतः, अस्माकम् अभिमतान् अनुकूलान् वरान् फलं कर्मफलं ददाति इत्येव वरदः इति। अथवा वरशब्दस्य गौः इत्यर्थः। तं ददाति, यजमानरूपेण दक्षिणात्वेन गां ददाति इत्युक्ते यज्ञे यजमानः दक्षिणां ददाति, तादृश यजमानरूपेण भगवान् एव दक्षिणां ददाति इत्येवं कल्पनं कृत्वा दक्षिणादातृ यजमानतादात्म्यारोपं कृत्वा वरं ददाति इति, गां दक्षिणात्वेन ददाति इति भगवान् स्तूयते। वरदाय नमः इति प्रयोक्तव्यम्। अनन्तरं वायुवाहनः इति। वायुः इत्यत्र वा गतिकन्धनयोः इति धातोः युक् प्रत्यये वायुः इति शब्दः जायते। वाहयति इति वाहनः। वायुं वाहयति इति वायुवाहनः अथवा वायूनां वाहनः वायुवाहनः। वाहनः इत्यत्र वह धातोः ण्यन्तं कृत्वा अनन्तरं
कर्तरि लुट् प्रत्ययः कर्तरि लुट् प्रत्यये कृते वाहनः इति लभ्यते तर्हि वायूनां वाहनः वायुवाहनः तस्मै वायुवाहनाय नमः अनन्तरं वासुदेवः इति सर्वत्र वसति अथवा सर्वम् अस्मिन् वसति अथवा सर्वान् वासयति वासयति इत्युक्ते आच्छादयति तत्त्वस्वरूपम् अज्ञानेन आच्छादयति इति आच्छादयति सर्वम् इति वासुः वसधातोः न्यन्तात् अथवा वसति इत्यर्थकधातोः वसधातोः धातुरर्थद्वयमस्ति वसति इति वा आच्छादयति इति वा आच्छादयति इत्यर्थकः यः वसुधातुः ततः एव वस्त्रम् इति लभ्यते निवासस्थानम् इत्यत्र वासार्थकः वसधातुः निवासार्थकः तत्र यस्मात् कस्माच्चित् धातोः अत्र उन् प्रत्यये वासुः इति रूपं लभ्यते दीव्यति इति देवः दिवधातोः अच् प्रत्ययः वासुश्चासौ देवश्चेति वासुदेवः इति वासुदेवाय नमः बृहद्भानुः बृहधातोः बृहिवृद्धौ इति धातोः अत् प्रत्यये बृहत् इति भा धातोः नुत् प्रत्यये भानुः इति बृहत् बृहन् भानुः बृहद्भानुः बृहन्तः चन्द्रसूर्य अग्नि रूपाः जगद्भासकाः भानवः अस्य इति वा बृहद्भानुः इति कर्तुं शक्यते बृहद्भानवे नमः इति प्रयोक्तव्यम् अनन्तरम् आदिदेवः आदिदेवः आ उपसर्गपूर्वकदान्य धातोः किप् प्रत्यये आदिः इति शब्दो जायते कारणम् इत्यर्थः दीवधातोः अच् प्रत्यये देवः इति जायते प्रकाशशीलः इत्यर्थः आदिश्चासौ देवश्च इत्यादिदेवः इति एकः अर्थः अथवा आदिर्नाम आदानम् इत्यर्थः ग्रहणं स्वीकरणम् इत्यर्थः भावार्थे किप् प्रत्ययः स्वप्नावस्थायां सर्वं जगत् भासयति भगवान् इति कृत्वा दीव्यति इति आदिदेवः जाग्रत्काले यद्यदनुभूतं वासनायाः प्रभावः स्वप्नदर्शनं नाम तर्हि तां वासनाम् आदाय दीव्यति स्वप्ने व्यवहरति इति आदिदेवः अथवा पूर्वोक्तरीत्या सर्वस्यापि कारणीभूतः अयं देवः इति कृत्वा आदिदेवः सुलभतया वक्तुं शक्यते आदिदेवाय नमः इति चतुर्थ्यां च भवति अनन्तरं पुरन्दरः इति तत्र दृ इति कश्चन धातुः दृविदारणे इति तस्य न्यन्तं कृत्वा अनन्तरं खच् प्रत्ययः तदा दरः इति भवति पुरम् इत्यत्रापि धातुः ततः विप्रत्ययं कृत्वा पूः इति शब्दः जननीयः पुरो धारयति इति पुरन्दरः धारयति इत्युक्ते विदारयति दुर्विदारणे इति धातुः खलु तर्हि पुरः धारयति विनाशयति असुराणां पुरः धारयति इति पुरन्दरः पुरन्दराय नमः इति च प्रयोगो भवति